साईबाबा अष्टोत्तरशतनामावळि। ॐ श्री साईनाथाय नमः। ॐ श्री लक्ष्मीनारायणाय नमः। ॐ कृष्णरामशिवमारुत्यादिरूपाय नमः। ॐ शेषशायिने नमः। ॐ गोदावरीतटशिरडिवासिने नमः। ॐ भक्तहृदयालय नमः। ॐ सर्वहृन्निलाय नमः। ॐ भूतवासाय नमः। ॐ भूतभविष्यद्भाववर्जिताय नमः। ॐ कालतीताय नमः। ॐ कालाय नमः। ॐ कालकालाय नमः। ॐ कालदर्पदमनाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ अमर्त्याय नमः। ॐ मर्त्यभयप्रदाय नमः। ॐ जीवधाराय नमः। ॐ सर्वधाराय नमः। ॐ भक्तवसनसमर्थाय नमः। ॐ भक्तवनप्रतिज्ञाय नमः। ॐ अन्नवस्त्रदाय नमः। ॐ आरोग्यक्षेमदाय नमः। ॐ धनमाङ्गल्यप्रदाय नमः। ॐ वृद्धिसिद्धिदाय नमः। ॐ पुत्रमित्रकलत्रबन्धुदाय नमः। ॐ योगक्षेमवहाय नमः। ॐ आपद्बान्धवाय नमः। ॐ मार्गबन्धवे नमः। ॐ भुक्तिमुक्तिस्वर्गापवर्गदाय नमः। ॐ प्रियाय नमः। ॐ प्रीतिवर्धनाय नमः। ॐ अन्तर्यामिने नमः। ॐ सच्चिदात्मने नमः। ॐ नित्यानन्दाय नमः। ॐ परमसुखदाय नमः। ॐ परमेश्वराय नमः। ॐ परब्रह्मणे नमः। ॐ परमात्मने नमः। ॐ ज्ञानस्वरूपिणे नमः। ॐ जगत्प्रीते नमः। ॐ भक्तानां मातृदातृपितामहाय नमः। ॐ भक्ताभयप्रदाय नमः। ॐ भक्तपराधीनाय नमः। ॐ भक्तानुग्रहतकाराय नमः। ॐ शरणागतवत्सलाय नमः। ॐ भक्तिशक्तिप्रदाय नमः। ॐ ज्ञानवैराग्यदाय नमः। ॐ प्रेमप्रदाय नमः। ॐ संशयहृदयदौर्बल्यपापकर्मवासनाक्षयहरकराय नमः। ॐ हृदयग्रन्थिभेदकाय नमः। ॐ कर्मध्वंसिने नमः। ॐ शुद्धसत्त्वस्थिताय नमः। ॐ गुणातीतगुणात्मने नमः। ॐ अनन्तकल्याणगुणाय नमः। ॐ अमितपराक्रमाय नमः। ॐ जयिने नमः। ॐ दूर्दर्शक्षोभ्याय नमः। ॐ अपराजिताय नमः। ॐ त्रिलोकेषु अविघातगतये नमः। ॐ अशक्यरहिताय नमः। ॐ सर्वशक्तिमूर्तये नमः। ॐ स्वरूपसुन्दराय नमः। ॐ सुलोचनाय नमः। ॐ बहुरूपविश्वमूर्तये नमः। ॐ अरूपव्यक्ताय नमः। ॐ अचिन्त्याय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वान्तर्यामिने नमः। ॐ मनोवागतीताय नमः। ॐ प्रेममूर्तये नमः। ॐ सुलभदुर्बलाय नमः। ॐ असहाय सहाय नमः। ॐ अनाथदीनबन्धुवे नमः। ॐ सर्वभारभृते नमः। ॐ अकर्मणे कर्मवासुकर्मिणे नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ तीर्थाय नमः। ॐ वासुदेवाय नमः। ॐ सताङ्गतये नमः। ॐ सत्पराणाय नमः। ॐ लोकनाथाय नमः। ॐ पावन अनघाय नमः। ॐ अमृशान्तुषे नमः। ॐ भास्करप्रभाय नमः। ॐ ब्रह्मचर्यतपश्चर्यादि सुवर्ताय नमः। ॐ सत्यधर्मपारायणाय नमः। ॐ सिद्धेश्वराय नमः। ॐ सिद्धसङ्कल्पाय नमः। ॐ योगेश्वराय नमः। ॐ भगवते नमः। ॐ भक्तवत्सलाय नमः। ॐ सत्पुरुषाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सत्यतत्त्वबोधकाय नमः। ॐ कामादिष्वध्वंसिने नमः। ॐ अभेदानन्दप्रभु भवप्रदाय नमः। ॐ समसर्वमदसम्मताय नमः। ॐ श्री दक्षिणामूर्तये नमः। ॐ श्री वेङ्कटेश्वरवर्मणाय नमः। ॐ अद्भुतानन्दचर्याय नमः। ॐ प्रपन्नार्तिहराय नमः। ॐ संसारसर्वदुःखक्षयकराय नमः। ॐ सर्ववित्सर्वमोतोमुखाय नमः। ॐ सर्वान्तर्बहिस्थिताय नमः। ॐ सर्वमङ्गलकराय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ समरसन्मार्गस्थापनाय नमः। ॐ श्री समर्थ सद्गुरु साईनाथाय नमः। ॐ श्री साईराम।